जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। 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 जटाधारां
पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं
सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः। जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव
दत्तात्रेयं महाभजः जटाधारां पाण्डुरङ्गशूलहस्तं कृपानिधिं सर्वरोगहरं देव दत्तात्रेयं महाभजः